ॐ श्रीसरस्वत्यै नमः। शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जहद्व्यापिनी वीणापुस्तकधारिणीमभयतां जाज्ञान्तकारापहां हस्ते स्फाटिकमालिकां विदहति पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदा शारदाम्। प्रथमं भारती नाम द्वितीयं च सरस्वती। प्रथमं भारती नाम द्वितीयं च सरस्वती। तृतीयं शारदा देवी चतुर्थं हंसवाहिनी। प्रथमं भारती नाम द्वितीयं च सरस्वती। प्रथमं भारती नाम। पञ्चमं जगदी ख्याता षष्ठं वागेश्वरी तथा। पञ्चमं जगदी ख्याता षष्ठं वागेश्वरी तथा। सप्तमं कुमुदे प्रोक्ता अष्टमं ब्रह्मचारिणी। प्रथमं भारती नाम द्वितीयं च सरस्वती। प्रथमं भारती नाम। नवमं बुधमाना च दशमं वरदायिनी। नवमं बुधमाना च दशमं वरदायिनी। एकादशं चन्द्रकान्ते द्वादशं भुवनेश्वरी। प्रथमं भारती नाम द्वितीयं च सरस्वती। प्रथमं भारती नाम। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठे नरः जिह्वाग्रे वसते नित्यं ब्रह्मरूपा सरस्वती। प्रथमं भारती नाम द्वितीयं च सरस्वती। प्रथमं भारती नाम। सरस्वती महाभागे विद्ये कमललोचने विश्वरूपे विशालाक्षीं विद्यां देहि नमोऽस्तु ते। सरस्वती महाभागे विद्ये कमललोचने विश्वरूपे विशालाक्षीं विद्यां देहि नमोऽस्तु ते। प्रथमं भारती नाम द्वितीयं च सरस्वती। प्रथमं भारती नाम। ॐ श्री सरस्वत्यै नमः।